ॐ नमो भगवते वासुदेवाय। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्मादस्य यदोऽन्वयाति तरतच्चार्तेष्वभिघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र सर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मप्रोञ्चितकैतवोऽत्र परमो निर्मत्सराणां सदां वेद्यं वास्तवमत्र वस्तु शिवदं तावत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतभिः शुश्रूषुभिस्तक्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुधं पिबत भागवतं रसमालयं मुहुरगो रसिका भुवि भावुकाः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरककादर आजुगाव पुत्रेधि तन्मयतया तरवोऽभिनेदु तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेघम् अध्यात्मदीपमतितीर्थितजां तमोदं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुमुनीनां। मूगं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैः वेदः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः। ध्यानावस्थितगद्गदेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुरा असुरगणा देवाय तस्मै नमः। कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म भासतां पुरतो मम। भूतेर्महद्भिर्य इमा पुरो विभु निर्माय शेदे यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलं गृहीष्ट भगवान् वचांसि मे। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः। अध एकत्रिंशत्तमोऽध्यायः। मैत्रेय उवाच तद उत्पन्नविज्ञाना आश्वदोक्ष च भाषितं स्मरन्द आत्मजे भार्या विसृज्य प्राव्रजन् गृहात् दीक्षिता ब्रह्मसत्रेण सर्वभूतात्ममेधसा प्रदीच्यां दिशि वेलायां सिद्धो भूद्यत्र जलिः तानिर्जितप्राणमनोवचोदृशो जिदासनान् शान्तसमानविग्रहान् परेमले ब्रह्मणि योजितात्मनः सुरासुरेड्यो ददृशे स्म नारदः तमागतं त उत्थाय प्रणिपत्याभिनन्द्य च पूजयित्वा यदादेशं सुगासीनं मदाब्रुवन् प्रचेतस ऊचुः स्वागतं ते सुदर्शेद्य दिष्ट्या नो दर्शनं गतः तव चक्रमणं ब्रह्मन् न भयावधारवेः यदादिष्टं भगवता शिवेनाधोक्षजेन च तद्गृहेषु प्रसक्तानां प्रायशः क्षिप्पितं प्रभो तन्न प्रद्योदयाध्यात्मं ज्ञानं तत्त्वार्थदर्शनं येनार्जसा तरिष्यामो दुस्तरं भवसागरम्। मैत्रेय उवाच इति प्रचेतसां पृष्टो भगवान् नारदो मुनिः भवत्युत्तमश्लोक आविष्टात्मा ब्रवीन्नृपान्। नारद उवाच तजन्मत्तानि कर्माणि तदायुस्तन्मनोवजः नृणां येनेह विश्वात्मा सेव्यते हरिरीश्वरः किं जन्मभिस्त्रिभिर्वेक शौक्ला सावित्रयाञ्चिकैः कर्मभिर्वो यत्रैः प्रोक्तैः पुंसोभिर्विबुधायुषां श्रुतेन तपसा वा किं वचोभिश्चित्तवृत्तिभिः बुद्ध्या वा किं निपुणया बलेनेन्द्रियराधसा किं वा योगेन सांख्येन न्यासत्स्वाध्यायरोरपि किं वा श्रेयोभिरन्यश्च न यात्रात्मप्रदो हरिः श्रेयसामपि सर्वेषाम् आत्मा ह्यवधिरर्थतः सर्वेषामभिभूतानां हरिरात्मात्मदप्रियः यदा तरोर्मूलनिषेचनेन तृप्यन्ति सत्कन्दभुजोपशाखाः प्राणोपकारा च यदेन्द्रियाणां तदैव सर्वाकरणमच्युतेज्य यदैव सूर्यात् प्रभवन्ति वारः
पुनश्च तस्मिन् प्रविशन्ति काले भूतानि भूमौ स्थिरजङ्गमानि तदा करावेव गुणप्रवाहकाम् एतत्पदं तज्जगदात्मनः परं सकृद्विभादं सविरुध्यदा प्रभां यदा सवो जाग्रति सुप्तशक्तयो द्रव्यक्रियाज्ञानभिदा भ्रमात्ययः यदा नभस्य भ्रदमः प्रकाशा भवन्ति रूपान् भवन्त्यनुक्रमात् एवं परे ब्रह्मणि शक्तयुस्त्वमु राजस्तमः सत्त्वमिति प्रभाकः तेनैकमात्मानमशेषदेहिनां कालं प्रधानं पुरुषं परेशं स्वचेतसाद्वगुणप्रभाकम् ऐत्मामिकभावेन भजध्वमधा दयया सर्वभूतेषु सन्तुष्ट्या येन केन वा सर्वेन्द्रियोपशान्त्या च तुष्यत्याशु जनार्दनक अपहत सकलैक्षणमात्मन् मन्यविरदमेदिदभावनोपहूतः निजं न वशगत्वमात्मनोऽयं न सरति छिद्रवदक्षरसतां कीं न भजति कुमनीषिणां स इज्यां हरिरदात्मनदनप्रियो रजरसज्ञः श्रुतधनकुलकर्मणां मदैर्ये विदधति पापमकिञ्जिरेषु स्वसु श्रियं यमुनचरितं तदर्थिनश्च द्विपदपदीन् विबुधांश यत्स्वपूर्णः न भजन्ति नृपभृत्यवर्गतन्त्रकां कथम् उपमुदिद्विसृजेत् पुमान् कृतज्ञः मैत्रेय उवाच इति प्रचेतसो जाजन् अन्या च भगवत्कथाः श्रावयित्वा ब्रह्मलोकं यय स्वायम्भुवो मुनिः तेऽपि तन्मुखनिर्यातं यशो लोकमलापकं हरेर्निशम्य तत्पादं ध्यायन्तस्तद्गतिं ययुः एतत्ते विहितं शक्त यन्मां त्वं परिपुष्टवान् प्रचेतसां नारदस्य संवादां हरिकीर्तनं श्रीशुक उवाच य एष उत्तानपदो मानवस्यानुवर्णितः वंशप्रियव्रतस्यापि निबोधनृपसत्तम यो नारदादात्मविद्या मधिगम्य पुनर्महीं भुक्त्वा विभज्य पुत्रेभ्य ऐश्वर्यं समगात्पदम् इमां तु कौशारविणोपवर्णितां क्षदा निशम्याजितवादस्तत्कदां प्रावृद्धभावो श्रुकलायुलो मुनेर्दधारमूर्ध्ना चरणं हृदा हरेः विदुर उवाच सोऽयमद्य महायोगिन् भवता करुणात्मना दर्शितस्तमसप्पारो यत्र किञ्जन वो हरिः श्रीशुक उवाच इत्यानम्यत्तमाम्रद्य विदुरो गजसाह्वयं स्वानां ददृक्षु प्रिययौ ज्ञातीनां निर्वृताशयः एतद्य शृणुयाद्राजन् राज्ञां हर्यर्पितात्मनाम् आयुर्धनं यशस्वस्ति गतिमैश्वर्यमाप्नुयात् इति श्रीमद्भागवते महापुराणे वैयासिक्याम् अष्टादशसहस्र्यां परमहंस्यां संहितायां चतुर्थस्कन्धे प्रचेत उपाख्यानं नाम एकत्रिंशतितमोऽध्यायः समाप्तोऽयं चतुर्थस्कन्धः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द।